कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। सर्वेभ्यो नमो नमः। मम नाम आदित्य भूये। मम अनुक्रमांक 2। सम्प्रति अहम केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री महाराज रणवीर सिंह परिसरस्य शिक्षाशास्त्री विद्याशाखायाः चतुर्थ सत्रार्धस्य छात्राध्यापक अस्मि। मम मार्गदर्शक डॉक्टर देवेंद्र मिश्र महोदय। मम विषय वस्तु अस्ति प्रथम पत्रस्य चतुर्थ अन्वयतेः पाठ्यचर्या निर्माणस्य प्रक्रिया। पाठ्यचर्या निर्माणं नाम शिक्षायाः उद्देश्यानुसारं विषयवस्तुनः शिक्षणपद्धतेः मूल्याङ्कनस्य च योजनाबद्धरूपेण निर्माणं प्रक्रियायाः प्रमुखाः चरणाः। सर्वप्रथमम् आवश्यकतानां विश्लेषणं नीड टू एनालाइसिस। अस्मिन् चरणे छात्राणां समाजस्य राष्ट्रस्य च आवश्यकता ज्ञायन्ते। किं प्रकारस्य ज्ञानं कौशलं मूल्यं च अपेक्षितम् इति निश्चितं भवति। द्वितीय उद्देश्यनिर्धारणम् ऑब्जेक्ट फॉर्मुलेशन। शिक्षायाः लक्षणानि स्पष्टतया निर्धारितानि भवन्ति। एते उद्देश्याः ज्ञानात्मकता भावात्मकता क्रियात्मकता च भवन्ति। तृतीय विषयवस्तु चयनं सिलेक्ट ऑफ कंटेंट। उद्देश्यानुसारम् उपयुक्ताः विषयवस्तु चयनं क्रियते। विषय सरलात् कठिनं प्रति ज्ञातात् अज्ञातं प्रति च व्यवस्थिता भवति। चतुर्थे विषयवस्तु संगठनम् ऑर्गनाइजेशन ऑफ कंटेंट। चयनिता विषयवस्तु क्रमबद्धतया विन्यस्यते। अध्ययाः पाठाः च युक्ताः संयोज्यन्ते। पंचमे शिक्षण अनुभव नियोजनम लर्निंग टू एक्सपीरियंस प्लानिंग। छात्राणां कृते उपयुक्ता शिक्षण अनुभव योजनां कृत्वा दीयन्ते। क्रीडा प्रयोगाः चर्चा परियोजना इत्यादयः समाविष्टाः भवन्ति। षष्ठमे शिक्षण विधि चयनं टीचिंग मेथड सिलेक्शन। उपयुक्ता शिक्षण पद्धतया निश्चिताः भवन्ति यथा व्याख्यानं पद्धति चर्चा निर्माणं क्रियात्मक शिक्षणम् इत्यादयः। मूल्यांकन प्रक्रिया इवोल्यूशन। छात्राणां प्रगतेः परीक्षणं क्रियते। छात्राणां प्रकल्प मौखिक परीक्षणम् इत्यादिभिः मूल्यांकनं भवति। अष्टमे पुनरावलोकनं तथा संशोधनं रिव्यू एंड रिविजन। समयानुसारं पाठ्यचर्या परीक्ष्यते तथा आवश्यकतानुसारं संशोध्यते। नवीन ज्ञानस्य समावेशः अपि क्रियते। उपसंहारं कुर्मः। एषा प्रक्रिया शिक्षाम् अधिकं प्रभाविनीं करोति। समीचीनरूपेण निर्माता पाठ्यचर्या छात्राणां सर्वाङ्गीनं विकासं सुनिश्चितयति एव। धन्यवादः।